हरिः श्री श्रीगणेशाय नमः अत श्री वेङ्कटेशस्तोत्रम् व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनपद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णकेशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर कक्षः सर्वदेवस्तुतो हरिः श्रीन्दृसिंहो महासिंहसूत्राकारपुरातनः रमानाथो महाभरता मधुरपुरुषोत्तमः महा। चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च राम भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवासश्रियपतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः तीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन् नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचन अपुत्रो लभते पुत्रान्निर्धनो धनवान् भवेत् रोगार्थमुच्यते रोगाद्बद्धो मुचेत बन्धनात् यद्यदिष्टतमं लोके तत्तत्प्रोप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदम् विष्णोर्लोकैकसोपानं सर्वैश्वर्यप्रदं सर्वैश्वर्यप्रदमृणां सर्वमङ्गलकारकं मायाविपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः श्रीकृष्णार्पणमस्तु